श्रीगुरुभ्यो नमः। हरिः ओम्। गन्धर्वो विश्वावसुः विश्वावसुः बकार इकार शकार द्वित्ववकार आकार बकार अकार सकार उकार विसर्जनीयाः। विश्वावसुः वकार ह्रस्वानुदात्त इकार शकार द्वित्ववकारोदात्त आकार वकार मृदुदर प्रयत्न प्रातिहत स्वरित स्वरगुणक अकार सकार प्रचय उकार विसर्जनीयाः। विश्वावसुः अर्धमात्रिकवकार एकमात्रिक ह्रस्वानुदात्त इकार अर्धमात्रिक विराम अन्वनुमात्रिक शकार द्वित्व अर्धमात्रिक वकार द्विमात्रिकोदात्त आकार अनुमात्रिक विराम अर्धमात्रिक वकार एकमात्रिक मृदुतर प्रयत्न प्रातिहत स्वरित स्वरगुणक अकार अनुमात्रिक विराम अर्धमात्रिक सकार एकमात्रिक प्रचय उकार अनुमात्रिक विराम अर्धमात्रिक विसर्जनीय द्विमात्रिक पद विरामाः। विश्वावसुः अर्धमात्रिक पराङ्गभूतवकार एकमात्रिक ह्रस्वानुदात्त इकार अर्धमात्रिक विराम अन्वनुमात्रिक पूर्वपराङ्गभूतशकार द्वित्व अर्धमात्रिक पराङ्गभूतवकार द्विमात्रिकोदात्त आकार अनुमात्रिक विराम अर्धमात्रिक पराङ्गभूतवकार एकमात्रिक मृदुतर प्रयत्न प्रातिहत स्वरित स्वरगुणक अकार अनुमात्रिक विराम अर्धमात्रिक पराङ्गभूत सकार एकमात्रिक प्रचय उकार अनुमात्रिक विराम अर्धमात्रिक पूर्वाङ्गभूत विसर्जनीय द्विमात्रिक पद विरामाः। विश्वावसुः संवृतकण्ठोत्थित संवारघोषाल्पप्राणाख्य बाह्य प्रयत्नसहितनादध्वनिजनिता उत्तरदन्ताग्रस्थानाधरोष्ठाभ्यन्तरान्तकरणे षट्स्पृष्टप्रयत्नार्धमात्रिकपराङ्गभूता चन्द्रदेवताकवैश्यजातिकवकारा संवृतकण्ठोत्थित संवाराख्य बाह्य प्रयत्नसहितनादध्वनिजनिता तालुस्थानाच्युपसंहृतकल्पौष्ठसहितजिह्वा मध्यकर्णविवृतप्रयत्नैकमात्रिका अग्निदेवताकक्षत्रियजातितमो गुणसहितकनिष्ठिकाङ्गुल्याज्यरेखान्यासयोग्या शरीरह्रासैथितगलबिलविनिःसृतमृदुध्वनिकवृषभरुतुल्यऋषभस्वरहेतुभूता हृदयस्थानोत्पन्न ह्रस्वानुदात्तस्वरगुणका अग्निदेवताकब्राह्मणजातिक इकार अर्धमात्रिक विरामा विवृतकण्ठोत्थितविवाराघोषमहाप्राणाख्य बाह्य प्रयत्नविशिष्टश्वासध्वनिजनिता तालुस्थानविवृतमध्यजिह्वा मध्यकर्णविवृतप्रयत्नान्वनुमात्रिकपूर्वपराङ्गभूता वायुदेवताकशूद्रजातिकशकारद्वित्वा संवृतकण्ठोत्थितसंवारघोषाल्पप्राणाख्य बाह्य प्रयत्नसहितनादध्वनिजनिता उत्तरदन्ताग्रस्थानासरोष्ठाभ्यन्तरान्तकरणे षट्स्पृष्टप्रयत्नार्धमात्रिकपराङ्गभूता चन्द्रदेवताकवैश्यजातिकवकारा संवृतकण्ठोत्थितसंवाराख्य बाह्य प्रयत्नसहितनादध्वनिजनिता अतिव्यस्तकल्पहनुस्थान तथा भूतौष्ठकरणविवृतप्रयत्नद्विमात्रिका भूमिदेवताकब्राह्मणजातिसत्त्वगुणसहिततर्जन्यङ्गुलिमध्यरेखान्यासयोग्या शरीरायामश्लक्ष्णीकृतगलबिलविनिःसृतपुरुषध्वनिका जारुततुल्यगान्धारस्वरहेतुभूता मूर्धस्थानोत्पन्नोदात्तस्वरगुणका वायुदेवताकब्राह्मणजातिक आकार अनुमात्रिक विराम संवृतकण्ठोत्थितसंवारघोषाल्पप्राणाख्य बाह्य प्रयत्नसहितनादध्वनिजनिता उत्तरदन्ताग्रस्थानाधरोष्ठाभ्यन्तरान्तकरणे षट्स्पृष्टप्रयत्नार्धमात्रिकपराङ्गभूता चन्द्रदेवताकवैश्यजातिकवकारा संवृतकण्ठोत्थितसंवाराख्य बाह्य प्रयत्नसहितनादध्वनिजनिता। अत्युपसंहृतकल्पहनुस्थान तथा भूतौष्ठकरणसंवृतप्रयत्नैकमात्रिका चन्द्रदेवताकवैश्यजातिरजोगुणसहितानामिकाङ्गुल्यञ्च रेखान्यासयोग्या उच्चैस्त्वनीचैस्त्वधर्मद्वयसमाहृतिजनिततदाश्रयविजातीया कोकिलरततुल्यपञ्चमस्वरहेतुभूतकर्णमूलस्थानोत्पन्नमृदुतरप्रयत्नप्रातिहतस्वरितस्वरगुणका वायुदेवताकब्राह्मणजातिक अकार अनुमात्रिकविरामा विवृतकण्ठोत्थितविवाराघोषमहाप्राणाख्यबाह्यप्रयत्नविशिष्टश्वासध्वनिजनिता उत्तरदन्तमूलाधोभागस्थानविवृतमध्यजिह्वाग्रकरणविवृतप्रयत्नार्धमात्रिकपराङ्गभूता भूमिदेवताकशूद्रजातिकसकारा संवृतकण्ठोत्थितसंवाराख्यबाह्यप्रयत्नसहितनादध्वनिजनिता दीर्घोन्नतोपसंहृतोत्तरोष्ठस्थान तथा भूतासरोष्ठकरणविवृतप्रयत्नैकमात्रिका सूर्यदेवताकशूद्रजातितमोगुणसहितमध्यमाङ्गुलिमध्यरेखान्यासयोग्या उच्चकल्पतद्विलक्षणक्रौञ्चक्वर्णतुल्यमध्यमस्वरहेतुभूता सर्वाङ्गस्थानोत्पन्नप्रजगस्वरगुणका भूमिदेवताकब्राह्मणजातिक उकार अनुमात्रिकविरामा विवृतकण्ठोत्थितविवाराघोषमहाप्राणाख्यबाह्यप्रयत्नविशिष्टश्वासध्वनिजनिता कण्ठोपरिभागस्थान तथो भागकरण विवृतप्रयत्नार्धमात्रिकपूर्वाङ्गभूता सूर्यदेवताकशूद्रजातिकविसर्जनीयद्विमात्रिकपदविरामाः। विश्वावसुः। हरिः ओम्।